మామూలుగానే కనబడదు అర్థం కాదు మళ్ళీ మీకు చూడదు. జై జై శంకర హర హర శంకర కాంచీ శంకర కామకోటి శంకర. శ్రీ కాంచి కామకోటి పీఠ హేలాపురి సంస్కృత వేద స్మార్త ప్రయోగ పాఠశాల జ్యోత్స్యుల పురుషోత్తమ వేదశాస్త్ర సభా నిర్వహణలో గత 18 నెలలుగా నిర్వహించుచున్నటువంటి పౌర్ణమి సందర్భముగా శ్రీ రుద్ర సహిత చండీ హోమములో వేద సన్మాన సభా ఫౌండేషన్ వారు ప్రతి నెలా కూడా ఈ పాఠశాల విద్యార్థుల అభివృద్ధి నిమిత్తమై మమ్మల్ని ప్రోత్సహిస్తూ ఉన్నారు. అలాగే అమెరికా నుండి శ్రీ రుద్రం స్కూల్ అని పరివారం కూడా మనని ఈ ప్రతి నెలా జరిగే చండీ హోమములో వారి కుటుంబ సభ్యులందరూ కూడా, అంటే కుటుంబం అంటే ఆ శ్రీరుద్ర స్కూల్ ఏదైతే ఉందో దాంట్లో అందరూ సభ్యులు కూడా దాంట్లో క్షేమంగా ఉండాలని కోరుతూ మనం హేలాపురి సంస్కృత పాఠశాల ప్రాంగణంలో నిర్వహించుతున్నటువంటి ఈ చండీ హోమం ఎందు అందరూ సుభిక్షంగా ఉండాలని కోరుకుంటూ ఈ సంకల్పం చెప్పుకుంటూ ఈ కార్యక్రమాన్ని ప్రారంభిస్తున్నాము. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. గణానాన్త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్నోతిభిः సీదసాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజనీవతి ధీనామవిత్రియవతు. గురుబ్రహ్మా గురుర్విష్ణుర్గురుర్దేవో మహేశ్వరః గురుః సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. ప్రాతరగ్నిం ప్రాతరింద్రగుం హవామహే ప్రాతర్మిత్రావరుణా ప్రాతరశ్వినా ప్రాతర్భగం భూషణం బ్రహ్మణస్పతిం ప్రాతః సోమముదరుద్రగుం హువేమ ప్రాతర్జితం భగముగ్రగుం హువేమ వయం పుత్రమదితేర్యో విధర్తా ఆదృశ్చిద్యం మన్యమానస్తురశ్చిద్రాజాఛిద్యం భగం భక్షీత్యాహ భగ ప్రణేదర్భగ సత్యరాధో భగే మాం ధియముదవదన్నః భగ ప్రణో జనజగోభిరశ్వైర్భగ ప్రణృభిర్వంతస్యామ ఉతేదానీం భగవంతస్యామోద ప్రవిద్వముద మధ్యే అహ్నాం ఉతోదితామఘవన్ సూర్యస్య వయం దేవానాగుం సుమతౌ స్యామ భగగేవ భగవాగుం అస్తు దేవాస్తేన వయం భగవంతస్యామ తంత్వా భగ సర్వగిజ్జో హవీమి సనో భగపురగేతా భవేహ సమధ్వరాయోషసో నమందధిక్రావేవ శుచయే పదాయ హర్వాచీనం వసువిదం భగన్నో రథమివాశ్వావాజిన ఆవహంతు అశ్వావతీర్గోమతీర్నభుషాసో వీరవతీ సదముచ్ఛందు భద్రాః ఘృతం దుహానా విశ్వతః ప్రపీనా యూయం బాధ స్వస్తిభిः సదా నః యోమాగ్నే భాగినగం సంతమథా భాగం చికీర్షతి అభాగమగ్నే తం కురు మామగ్నే భాగినం కురు సదసస్పతిమద్భుతం ప్రియమింద్రస్య కామ్యం శనిం మేధామయాశిషం
आ ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायतामास्मिन् राष्ट्रे राजन्य ईशव्यः शूरो महारथो जायतां दोग्ध्रीधेनुर्वोढा नड्वा नाशः सप्तः पुरन्धिर्योषा जिष्णुरधेष्ठ सभेजो युवास्य यजमानस्य वीरो जायतां निकामे निकामेन पर्जन्यो वर्षतु फलिन्यो न ओषधयः पच्यन्तां योगक्षेमो नः कल्पताम् अर्ध्यास्महव्यैर्नमसोपसद्य मित्रं देवं मित्रधेयन्नो अस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदस्य वीराः चित्रन्नक्षत्रमुदगात् पुरस्तात् अनुराधा सगिति यद्वदन्ति तन्मित्रयेति भजभिर्देवयानैः हिरण्ययैर्विदतैरन्तरिक्षे। श्री कांची परमाचार्याय नमः। चंद्रशेखर स्वामिने नमः। श्री गुरुभ्यो नमः। हरि ओम। अपवित्रः पवित्रो वा सर्वावस्थांगतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः आचम्य ओम केशवाय स्वाहा, ओम नारायणाय स्वाहा, ओम माधवाय स्वाहा, ओम गोविंदाय नमः, ओम विष्णुवे नमः, मधुसूदनाय नमः, ओम त्रिविक्रमाय नमः, ओम वामनाय नमः, ओम श्रीधराय नमः, ओम ऋषिकेशाय नमः, ओम पद्मनाभाय नमः, ओम दामोदराय नमः, ओम संकर्षणाय नमः, ओम वासुदेवाय नमः, ओम प्रद्युम्नाय नमः, ओम अनिरुद्धाय नमः, ओम पुरुषोत्तमाय नमः, ओम अधोक्षजाय नमः, ओम नारसिंहाय नमः, ओम अच्युताय नमः, ओम जनार्दनाय नमः, ओम उपेन्द्राय नमः, ओम हरये नमः, ओम श्रीकृष्णाय नमः, ओम श्रीकृष्ण परब्रह्मणे नमो नमः। उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः एतेषाम् अविरोधेन ब्रह्मकर्म समारभे प्राणायामे विनियोगः। ओम भूः भूर्भुवस्सुवरोम् मम च यजमानस्य च उपात्ता समस्त दुरितक्षयद्वारा श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभे शोभने मुहूर्ते श्री महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्धे श्वेत वराह कल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथम पादे जम्बूद्वीपे भरतवर्षे भरतखंडे मेरोः दक्षिण दिग्भागे श्रीशैलस्य ईशान्य प्रदेशे कृष्णा गोदावर्योः मध्यप्रदेशे श्री कांची कामकोटिपीठ हेलापुरी संस्कृत वेद स्मार्त प्रयोग पाठशाला गोशाला सन्निधौ समस्त देवता ब्राह्मण हरिहर गुरुचरण सन्निधौ अस्मिन् वर्तमान व्यवहारिक चांद्रमानेन स्वस्ति श्री पराभवनाम संवत्सरे उत्तरायणे ग्रीष्म ऋतौ मलमास प्रयुक्त ज्येष्ठ मासे शुक्लपक्षे पौर्णमायां वासरः वासरस्तु भानुवासरे शुभ नक्षत्रे शुभयोग शुभकर्ण एवं गुण विशेषण विशिष्टायाम शुभ तिथौ श्री परमेश्वर मुद्दिश्य श्री परमेश्वर प्रीत्यर्थम श्रीमान श्रीमतः काश्यप सगोत्रः वेंकट सूर्यजेन्द्र शर्मा नामधेयः धर्मपत्नीतमेतः श्रीमतः काश्यप सगोत्रोद्भवस्य वेंकट सूर्यजेन्द्र शर्मा नामधेयस्य धर्मपत्नीतमेतस्य तथा कुटुंबस्य आयुष्याभिवृद्ध्यर्थं श्री कांची कामकोटिपीठ हेलापुरी संस्कृत वेद स्मार्त प्रयोग पाठशाला सन्निधौ श्रीमान श्रीमतः गौतम सगोत्रः सुब्बय्य शास्त्री नामधेयः स्वाति नक्षत्रे तुलाराशो जातायाः धर्मपत्नीतमेतस्य धर्मपत्न्याः माधुरी नामधेयवत्याः अश्विनी नक्षत्रे मेषराशो जातायाः सा कुटुंबस्य आरोग्यदा फलसिद्ध्यर्थं यजमानस्य कुमार्याः गौतम सगोत्रवती गायत्री साई नामधेयवती अश्विनी नक्षत्रे मेषराशो जातायाः सा कुटुंबस्य आरोग्यदा फलसिद्ध्यर्थं यजमानस्य द्वितीय कुमार्याः गौतम सगोत्रवत्या
नामधेयवत्याः श्रीलक्ष्मीकृष्णप्रिया नामधेयवत्याः हस्तानक्षत्रे कन्या राशौ जातायाः सह कुटुम्बस्य आरोग्यदा फलसिद्ध्यर्थं श्रीमान् श्रीमतः हरिदसगोत्रः वेङ्कटराघवाचार्युलु नामधेयस्य पूर्वाभाद्रा नक्षत्रे कुम्भराशौ जातायाः धर्मपत्न्याः विजयलक्ष्मी नामधेयवत्याः पूर्वाषाढा नक्षत्रे धनुराशौ जातायाः यजमानस्य ज्येष्ठकुमारस्य बालश्रीनिवास रंगनाथ शर्मा नामधेयस्य मृगशिरा नक्षत्रे वृषभराशौ जातायाः यजमानस्य द्वितीयकुमारस्य हरितसगोत्रः बालश्रीनिवास रामं नामधेयस्य रेवती नक्षत्रे मीनराशौ जातायाः सह कुटुम्बस्य आरोग्यदा फलसिद्ध्यर्थं यजमानस्य तृतीयकुमारस्य हरितसगोत्रः बालश्रीनिवास रविकिरण शर्मा नामधेयस्य पुष्यमी नक्षत्रे कर्काटकराशौ जातायाः सह कुटुम्बस्य आरोग्यदा फलसिद्ध्यर्थं श्रीमान् श्रीमतः हरितसगोत्रः शेखर नामधेयस्य पुनर्वसु नक्षत्रे मिथुन राशौ जातायाः यजमानस्य धर्मपत्न्याः राजश्री नामधेयवत्याः श्रवणा नक्षत्रे मकर राशौ जातायाः यजमानस्य कुमार्याः कात्यायिनी नामधेयवत्याः मखा नक्षत्रे सिंहराशौ जातायाः यजमानस्य द्वितीयकुमार्याः रश्मि श्रीनिधि नामधेयवत्याः रोहिणी नक्षत्रे वृषभराशौ जातायाः सह कुटुम्बस्य आरोग्यदा फलसिद्ध्यर्थं श्रीमान् श्रीमतः कौशिकसगोत्रः वीरराघवन् नामधेयस्य रेवती नक्षत्रे मीनराशौ जातायाः यजमानस्य धर्मपत्न्याः पद्मिनी नामधेयवत्याः यजमानस्य कुमार्याः वसन्ता नामधेयवत्याः धनिष्ठा नक्षत्रे कुम्भराशौ जातायाः यजमानस्य द्वितीयकुमारस्य अक्षय नामधेयस्य स्वाति नक्षत्रे तुला राशौ जातायाः सह कुटुम्बस्य आरोग्यदा फलसिद्ध्यर्थं विद्याभिवृद्ध्यर्थं श्रीमान् श्रीमतः भारद्वाजगोत्रः गंगाधरं नामधेयस्य अश्विनी नक्षत्रे मेषराशौ जातायाः धर्मपत्न्याः विजय नामधेयवत्याः विशाखा नक्षत्रे तुला राशौ जातायाः सह कुटुम्बस्य आरोग्यदा फलसिद्ध्यर्थं श्रीमान् श्रीमतः भारद्वाजगोत्रः रामनाथं नामधेयस्य रेवती नक्षत्रे मीनराशौ जातायाः यजमानस्य धर्मपत्न्याः भार्गवी नामधेयवत्याः स्वाति नक्षत्रे तुला राशौ जातायाः यजमानस्य कुमार्याः कार्तिक श्रीमयी नामधेयवत्याः अश्विनी नक्षत्रे मेषराशौ जातायाः आरोग्यदा फलसिद्ध्यर्थं श्रीमान् श्रीमतः भारद्वाजगोत्रः प्रसाद नामधेयस्य हस्ता नक्षत्र जातस्य यजमानस्य धर्मपत्न्याः अनघा नामधेयवत्याः रोहिणी नक्षत्र जातायाः यजमानस्य कुमार्याः निष्का नामधेयवत्याः स्वाति नक्षत्र जातायाः यजमानस्य द्वितीयकुमार्याः आद्या नामधेयवत्याः पुष्यमी नक्षत्र जातायाः सह कुटुम्बस्य आरोग्यदा फलसिद्ध्यर्थं श्रीमान् श्रीमतः कौशिकसगोत्रः भास्कर शर्मा नामधेयस्य पूर्वाषाढा नक्षत्र जातायाः यजमानस्य धर्मपत्न्याः उमा सुन्दरी नामधेयवत्याः श्रवणा नक्षत्र जातायाः यजमानस्य कुमारस्य आदित्य शर्मा नामधेयस्य पुष्यमी नक्षत्र जातायाः यजमानस्य कुमारस्य अर्जुन शर्मा नामधेयस्य रेवती नक्षत्र जातायाः सह कुटुम्बस्य आरोग्यदा फलसिद्ध्यर्थं श्रीमान् श्रीमतः भारद्वाजगोत्रः शबरीशं चंद्रहास नामधेयस्य मखा नक्षत्र जातायाः धर्मपत्नी समेतस्य विद्या सुब्रह्मण्यं नामधेयस्य विशाखा नक्षत्र जातायाः आरोग्यदा फलसिद्ध्यर्थं कुमारस्य अनिरुद्ध चंद्रहासन शबरीशं नामधेयस्य श्रवणा नक्षत्र जातायाः यजमानस्य कुमार्याः वेदिका नामधेयवत्याः मृगशिरा नक्षत्र जातायाः सह कुटुम्बस्य आरोग्यदा फलसिद्ध्यर्थं श्रीमान् श्रीमतः आत्रेयसगोत्रः श्रीनिवासुलु नामधेयस्य पूर्वफल्गुनी नक्षत्र जातायाः धर्मपत्नी समेतस्य अनुराधा नक्षत्र जातायाः आश्लेषा नक्षत्र जातायाः यजमानस्य कुमारस्य रामकौशिक नामधेयस्य पुनर्वसु नक्षत्र जातायाः सह कुटुम्बस्य आरोग्यदा फलसिद्ध्यर्थं श्रीमान् श्रीमतः भारद्वाजगोत्रः तेजा नामधेयवत्याः आरुद्रा नक्षत्र जातस्य यजमानस्य धर्मपत्न्याः दुर्गा मौनिका नामधेयवत्याः पूर्वफल्गुनी नक्षत्र जातायाः यजमानस्य कुमारस्य हर्यक्ष नामधेयस्य पुष्यमी नक्षत्र जातायाः कुमार्याः धन्वी शताक्षी नामधेयवत्याः पूर्वाषाढा नक्षत्र जातायाः सह कुटुम्बस्य आरोग्यदा फलसिद्ध्यर्थं श्रीमान् श्रीमतः भारद्वाजगोत्रः श्री रामाराव नामधेयस्य पूर्वाभाद्रा नक्षत्र जातायाः
धर्मपत्नीतमेतस्य शैलजा नामधेयस्य श्रवणा नक्षत्रजातायाः कुमार्याः हास्यप्रिया नामधेयवत्याः पुनर्वसु नक्षत्रजातायाः सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः आत्रेयसगोत्रः चन्द्रशेखर नामधेयस्य रेवती नक्षत्रजातायाः धर्मपत्नीतमेतस्य पुष्पलता नामधेयवत्याः हस्ता नक्षत्रजातस्य कुमारस्य विक्रांत नामधेयस्य रोहिणी नक्षत्रजातायाः कुमार्याः पल्लवी नामधेयवत्याः उत्तर फल्गुनी नक्षत्रजातायाः सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थम् श्रीमान् श्रीमतः आत्रेयसगोत्रः श्रीनिवास नामधेयस्य पुनर्वसु नक्षत्रजातायाः धर्मपत्नीतमेतस्य ज्योति नामधेयवत्याः शतभिषा नक्षत्रजातायाः कुमार्याः श्री त्रिपुरा नामधेयवत्याः पुष्यमी नक्षत्रजातायाः सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः कौशिकसगोत्रः प्रभाकर नामधेयस्य उत्तराषाढा नक्षत्रजातायाः धर्मपत्नीतमेतस्य धर्मपत्न्याः राज्यलक्ष्मी नामधेयवत्याः चित्ता नक्षत्रजातायाः कुमार्याः नित्या नामधेयस्य पूर्वाभाद्रा नक्षत्रजातायाः द्वितीय कुमारस्य निहान्त नामधेयस्य उत्तर फल्गुनी नक्षत्रजातायाः सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः हरितसगोत्रः चिदंबर सुब्रह्मण्य शर्मा नामधेयस्य उत्तरा नक्षत्रजातायाः धर्मपत्नीतमेतस्य जयलक्ष्मी नामधेयवत्याः आरुद्रा नक्षत्रजातायाः कुमारस्य चिदंबर स्वामीनाथ शर्मा नामधेयस्य रेवती नक्षत्रे मीनराशो जातायाः सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः कौंडिन्यसगोत्रः रामचंद्रुनि श्रीकांत नामधेयस्य मृगशिरा नक्षत्रजातायाः धर्मपत्नीतमेतस्य अनुपमा नामधेयवत्याः पूर्वाषाढा नक्षत्रजातायाः कुमारस्य ऋषि नामधेयवत्याः स्वाति नक्षत्रजातायाः सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः हरितसगोत्रः महादेव शर्मा नामधेयस्य पुष्यमी नक्षत्रजातायाः धर्मपत्नीतमेतस्य कल्याणी नामधेयवत्याः मखा नक्षत्रजातायाः सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः हरितसगोत्रः गोपीकृष्ण नामधेयस्य चित्ता नक्षत्रजातायाः धर्मपत्नीतमेतस्य उषा रंजनी नामधेयवत्याः हस्ता नक्षत्रजातायाः कुमारस्य श्रीहर्ष नामधेयस्य हस्ता नक्षत्रजातायाः सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः जनकलगोत्रः रघु नामधेयस्य मखा नक्षत्रजातायाः धर्मपत्नीतमेतस्य आदप पावनी नामधेयवत्याः शतभिषा नक्षत्रजातायाः कुमार्याः देवलेखा नामधेयस्य आरुद्रा नक्षत्रजातायाः सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः गौतमसगोत्रः राजाराव नामधेयस्य चित्ता नक्षत्रजातस्य सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं यजमानस्य कुमार्याः मोक्षा नामधेयवत्याः पूर्वाषाढा नक्षत्रजातस्य सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः कौंडिन्यसगोत्रः उत रवितेज नामधेयस्य विशाखा नक्षत्रजातायाः धर्मपत्नीतमेतस्य अश्विनी नामधेयवत्याः यजमानस्य नक्षत्राः अश्विनी नक्षत्रजातायाः सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं वंशाभिवृद्ध्यर्थं श्रीमान् श्रीमतः कौंडिन्यगोत्रः नटराज नामधेयस्य उत्तरा नक्षत्रजातायाः धर्मपत्नीतमेतस्य लक्ष्मी प्रसन्ना नामधेयस्य उत्तराभाद्रा नक्षत्रजातायाः कुमारस्य वरुण नामधेयस्य हस्ता नक्षत्रजातायाः कुमारस्य अनुप नामधेयस्य कृत्तिका नक्षत्रजातायाः सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः काश्यपसगोत्रः वेंकटभरत नामधेयस्य धनिष्ठा नक्षत्रजातायाः धर्मपत्नीतमेतस्य श्रीवल्ली नामधेयस्य रोहिणी नक्षत्रजातायाः कुमारस्य विहान नामधेयस्य कृत्तिका नक्षत्रजातायाः सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः कौंडिन्यसगोत्रः रामचंद्रुनि श्रीकांत नामधेयस्य मृगशिरा नक्षत्रजातस्य धर्मपत्नीतमेतस्य अनुपमा नामधेयवत्याः कुमार्याः कुमारस्य ऋषि नामधेयस्य स्वाति नक्षत्रजातायाः सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः काश्यपसगोत्रः सतीश कृष्ण नामधेयस्य मखा नक्षत्रजातायाः धर्मपत्नीतमेतस्य सुजाता नामधेयवत्याः आश्लेषा नक्षत्रजातायाः कुमार्याः मनोज्ञा नामधेयवत्याः मखा नक्षत्रजातायाः सह कुटुम्बस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः दक्षिणामूर्तिमहर्षिगोत्रः श्रीधर चिन्ना नामधेयस्य विशाखा नक्षत्रजातायाः धर्मपत्नीतमेतस्य लक्ष्मी सिंधु नामधेयवत्याः अश्विनी नक्षत्रजातायाः
यजमानस्य कुमारस्य कुमारयोः रुद्रा नामधेयस्य स्वाति नक्षत्रजातायाः कुमार्याः राज्ञी नामधेयवत्याः चित्ता नक्षत्रजातस्य सहकुटुम्बस्य आरोग्यदाबलसिद्ध्यर्थं श्रीमान् श्रीमतः सोलालगोत्रः श्रीधर नामधेयस्य धर्मपत्नीसमेतस्य रजनी नामधेयस्य पुष्मी नक्षत्रजातायाः कुमार्याः अंजलि नामधेयस्य आरुद्रा नक्षत्रजातायाः सहकुटुम्बस्य आरोग्यदाबलसिद्ध्यर्थं श्रीमान् श्रीमतः ताडिपालगोत्रः वेंकटेश्वरराव नामधेयस्य पुनर्वधू नक्षत्रजातायाः धर्मपत्नीसमेतस्य श्रीदेवी नामधेयस्य रेवती नक्षत्रजातायाः कुमारस्य तरुण साई नामधेयस्य विशाखा नक्षत्रजातायाः सहकुटुम्बस्य आरोग्यदाबलसिद्ध्यर्थं श्रीमान् श्रीमतः श्रीवात्सवजमदग्निगोत्रः प्रदीप कुमार नामधेयस्य आश्लेषा नक्षत्रजातायाः धर्मपत्नीसमेतस्य गायत्री नामधेयवत्याः उत्तरा नक्षत्रजातायाः कुमारस्य श्रेयास कृष्णा नामधेयस्य मखा नक्षत्रजातायाः सहकुटुम्बस्य आरोग्यदाबलसिद्ध्यर्थं श्रीमान् श्रीमतः कल्लेकोट्टि महर्षिगोत्रः षण्मुखं कंदस्वामी नामधेयस्य हस्ता नक्षत्रजातायाः धर्मपत्नीसमेतस्य गायत्री नामधेयवत्याः कृत्तिका नक्षत्रजातायाः कुमारस्य कुमारयोः श्री हरिश्चित् नामधेयस्य मृगशिरा नक्षत्र नामधेयस्य प्रतीका नामधेयस्य उत्तरा नक्षत्रजातायाः सहकुटुम्बस्य आरोग्यदाबलसिद्ध्यर्थं श्रीमान् श्रीमतः वेण्डिपाळगोत्रः प्रवीण नामधेयस्य चित्ता नक्षत्रजातायाः धर्मपत्नीसमेतस्य प्रशान्ति नामधेयवत्याः श्रवणा नक्षत्रजातायाः कुमारस्य अद्वैत नामधेयस्य उत्तराभाद्रा नक्षत्रजातायाः अद्रित् नामधेयस्य अदित्रि नामधेयस्य आरुद्रा नक्षत्रजातायाः सहकुटुम्बस्य आरोग्यदाबलसिद्ध्यर्थं श्रीमान् श्रीमतः पैडबाळगोत्रः राम वेंकट सत्यनारायणराव नामधेयस्य चित्ता नक्षत्रजातायाः धर्मपत्नीसमेतस्य कृष्णकमला नामधेयवत्याः मखा नक्षत्रजातायाः कुमार्याः श्रीकर साकेत राम नामधेयस्य रेवती नक्षत्रजातायाः कुमार्याः श्रुति सायिश्री नामधेयवत्याः कन्या राशोजातायाः सहकुटुम्बस्य आरोग्यदाबलसिद्ध्यर्थं श्रीमान् श्रीमतः रत्नस ब्रह्मर्षिगोत्रः नरेश नामधेयस्य शतभिषा नक्षत्रजातायाः धर्मपत्नीसमेतस्य रजनी नामधेयवत्याः पुष्मी नक्षत्रजातायाः कुमार्याः वेदाग्रिणी नामधेयवत्याः आरुद्रा नक्षत्रजातायाः कुमार्याः व्याहृति नामधेयवत्याः स्वाति नक्षत्रजातायाः सहकुटुम्बस्य आरोग्यदाबलसिद्ध्यर्थं श्रीमान् श्रीमतः काश्यप गोत्रः लीलाशंकर नामधेयस्य भरणी नामधेयस्य धर्मपत्नीसमेतस्य श्री षण्मुख अलेख्या नामधेयवत्याः हस्ता नक्षत्रजातायाः कुमार्याः ऋत्विक नामधेयस्य चित्ता नक्षत्रजातायाः कुमार्याः जयाश कार्तिक नामधेयस्य उत्तराषाढा नक्षत्रजातायाः सहकुटुम्बस्य आरोग्यदाबलसिद्ध्यर्थं श्रीमान् श्रीमतः जाब्रेयस गोत्रः श्रीनिवासनो नामधेयस्य उत्तराषाढा नक्षत्रजातायाः धर्मपत्नीसमेतस्य राजश्री नामधेयवत्याः चित्ता नक्षत्रजातायाः सहकुटुम्बस्य आरोग्यदाबलसिद्ध्यर्थं वंशाभिवृद्ध्यर्थं श्रीमान् श्रीमतः जुरिल्ल गोत्रः श्रीधर नामधेयस्य श्रवणा नक्षत्रजातायाः धर्मपत्नीसमेतस्य अपर्ण कस्तूरी नामधेयवत्याः उत्तराषाढा नक्षत्रजातायाः कुमार्याः रुचिरा नामधेयवत्याः उत्तराषाढा नक्षत्रजातायाः कुमार्याः ऋत्विक नामधेयस्य भरणी नक्षत्रजातायाः सहकुटुम्बस्य आयुष्याभिवृद्ध्यर्थं श्रीमान् श्रीमतः वल्लुट्लगोत्रः रवीन्द्रबाबु नामधेयस्य धर्मपत्नीसमेतस्य सुजाता नामधेयवत्याः कुमार्याः धन्विश्रीदेवी नामधेयवत्याः उत्तराभाद्रा नक्षत्रजातायाः सहकुटुम्बस्य आरोग्यदाबलसिद्ध्यर्थं श्रीमान् श्रीमतः भरत महर्षिगोत्रः माधव मोहन नामधेयस्य मखा नक्षत्रजातायाः धर्मपत्नीसमेतस्य प्रतिभा भारती नामधेयवत्याः उत्तरफल्गुनी नक्षत्रजातायाः कुमार्याः पूजश्री सौम्य तेजस्विनी नामधेयवत्याः हस्ता नक्षत्रजातायाः सहकुटुम्बस्य आरोग्यदाबलसिद्ध्यर्थं श्रीमान् श्रीमतः जगद्भरणगोत्रः श्रीकान्त नामधेयस्य उत्तराभाद्रा नक्षत्रजातायाः कुमार धर्मपत्नीसमेतस्य विशालाक्षी नामधेयवत्याः उत्तराभाद्रा नक्षत्रजातायाः कुमार्याः श्राविका नामधेयवत्याः श्रवणा नक्षत्रजातायाः कुमार्याः हंसिका नामधेयवत्याः धनिष्ठा नक्षत्रजातायाः सहकुटुम्बस्य आरोग्यदाबलसिद्ध्यर्थं श्रीमान् श्रीमतः अक्षन्तरगोत्रः प्रवीण कुमार नामधेयस्य स्वाति नक्षत्रजातायाः धर्मपत्नीसमेतस्य प्रमीला नामधेयवत्याः हस्ता नक्षत्रजातायाः कुमारस्य ध्रुव आद्विक नामधेयस्य आश्लेषा नक्षत्रजातायाः कुमार्याः निर्वी नामधेयवत्याः अनुराधा नक्षत्रजातायाः
कुटुंबस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः शौनकसगोत्रः राम शिव कार्तिक नामधेयस्य चित्ता नक्षत्रजातायाः धर्मपत्नीतमेतस्य नागधौजन्या नामधेयवत्याः पूर्वाषाढा नक्षत्रजातायाः कुमारस्य वैकुण्ठ तेजस् सात्विक नामधेयस्य विशाखा नक्षत्रजातायाः सह कुटुंबस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः मिथुनकुलगोत्रः उमामहेश्वरराव नामधेयस्य अश्विनी नक्षत्रजातायाः धर्मपत्नीतमेतस्य अवन्ती नामधेयवत्याः शतभिषा नक्षत्रजातायाः कुमारस्य शिवसायी नामधेयवत्याः पुब्बा नक्षत्रजातस्य कुमार्याः श्री प्रसूना नामधेयवत्याः श्रवणा नक्षत्रजातस्य सह कुटुंबस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः मुत्सुंगुटराल गोत्रः राम मोहन रेड्डी नामधेयस्य चित्ता नक्षत्रजातायाः धर्मपत्नीतमेतस्य लावण्या नामधेयवत्याः भरणी नक्षत्रजातायाः कुमारस्य जतिन साई रेड्डी नामधेयस्य श्रवणा नक्षत्रजातायाः कुमार्याः नंदित नामधेयस्य रोहिणी नक्षत्रजातायाः सह कुटुंबस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः शिवगोत्रः रमेश षण्मुख सुंदरम नामधेयस्य रेवती नक्षत्रजातायाः धर्मपत्नीतमेतस्य सात्वी स्वाति लावण्या नामधेयवत्याः स्वाति नक्षत्रजातायाः सह कुटुंबस्य आरोग्यता फलसिद्ध्यर्थं यजमानस्य कुमार्याः मृदुला नामधेयवत्याः चित्ता नक्षत्रजातस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः पेरिशट्लगोत्रः श्रीकान्त नामधेयस्य श्रवणा नक्षत्रजातायाः धर्मपत्नीतमेतस्य पावनी नामधेयवत्याः अश्विनी नक्षत्रजातायाः कुमारस्य निश्रित नामधेयस्य स्वाति नक्षत्रजातायाः सह कुटुंबस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः ओंगूरगोत्रः गोंगूरगोत्रः श्रीनिवास विनीत नामधेयस्य पुनर्वसो नक्षत्रजातायाः धर्मपत्नीतमेतस्य हर्षिणी नामधेयस्य उत्तराभाद्रा नक्षत्रजातायाः सह कुटुंबस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः गोंगूरगोत्रः उमाकांत रेड्डी नामधेयस्य उत्तरा नक्षत्रजातायाः धर्मपत्नीतमेतस्य भवानी नामधेयवत्याः उत्तराषाढा नक्षत्रजातायाः सह कुटुंबस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः ताडबाळगोत्रः वेद व्यास नामधेयस्य मृगशिरा नक्षत्रजातायाः धर्मपत्नीतमेतस्य शिल्प स्वाति नामधेयवत्याः कुमारस्य शौर्य व्यास नामधेयस्य हस्ता नक्षत्रजातायाः कुमारस्य ईशान व्यास नामधेयस्य कृत्तिका नक्षत्रजातायाः सह कुटुंबस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः रेचर्लगोत्रः रामाञ्जलेय नामधेयस्य पूर्वाभाद्रा नक्षत्रजातायाः धर्मपत्नीतमेतस्य तुलसी नामधेयवत्याः विशाखा नक्षत्रजातायाः कुमारस्य रुद्र कार्तिकेय नामधेयस्य मूला नक्षत्रजातस्य सह कुटुंबस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः मार्कंडेय गोत्रः श्रीनिवासराव नामधेयस्य अनुराधा नक्षत्रजातस्य धर्मपत्नीतमेतस्य अनुषा नामधेयवत्याः आर्द्रा नक्षत्रजातायाः कुमार्याः ज्वलिता नामधेयवत्याः उत्तराषाढा नक्षत्रजातायाः धर्मकुटुंबस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः पापालगोत्रः सुरेश कुमार नामधेयस्य धर्मपत्नीतमेतस्य ज्योति नामधेयवत्याः कुंभराशो जातायाः कुमारस्य साई सुहास नामधेयस्य कर्काटकगोत्रः कर्काटकराशो जातायाः सह कुटुंबस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः नंदीश्वर गोत्रः रमेश नामधेयस्य विशाखा नक्षत्रजातायाः धर्मपत्नीतमेतस्य वैजयन्तीमाला नामधेयस्य ज्येष्ठा नक्षत्रजातायाः कुमार्याः भुवनश्री नामधेयस्याः ज्येष्ठा नक्षत्रजातायाः द्वितीयकुमार्याः प्रियांशी नामधेयवत्याः चित्ता नक्षत्रजातायाः सह कुटुंबस्य आरोग्यता फलसिद्ध्यर्थं श्रीमान् श्रीमतः व्यंबल्यगोत्रः प्रसाद नामधेयस्य धर्मपत्नीतमेतस्य जयश्री नामधेयस्य कुमार्याः तन्वी हंसिका नामधेयवत्याः द्वितीय कुमार्याः श्रीमित्रा नामधेयवत्याः कुमार्याः खनिजा नामधेयस्य सह कुटुंबस्य आरोग्यता फलसिद्ध्यर्थं